गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुसाक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। नारायणं पद्मभुवं वसिष्ठं शक्तिं च तत्पुत्र पराशरं च व्यासं शुकं गौडपदं महान्तं गोविन्दयोगीन्द्रमथास्य शिष्यं श्रीशङ्कराचार्यम् अथास्य पद्मपादं च हस्तामलकं च शिष्यं तन्तोटकं वार्तिककारमन्यान् अस्मद्गुरून् सन्ततमानतोऽस्मि। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादशङ्करं लोकशङ्करम्। अपारकरुणासिन्धुं ज्ञानदं शान्तरूपिणं श्रीचन्द्रशेखरगुरुं प्रणमामि मुदान्वहम्। देवे देहे च देशे च भक्त्यारोग्यसुखप्रदं बुध पामर सेव्यन्तं श्रीजयेन्द्रं नमाम्यहम्। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। श्रीचरणानाम् अनुग्रहेण गुरुपरम्परा अनुग्रहेण च एतद् तुरीयाश्रम स्वीकरणकार्यक्रमः सम्यक् सम्पन्नः। सनातनधर्मसंरक्षणार्थम् अद्वैततत्त्वसिद्धान्तस्य प्रचारार्थं ब्रह्मसत्यं जगन्मिथ्या जीवो ब्रह्मैव नापरः इति औपनिषद तत्त्वस्य मतस्य प्रचारार्थं काञ्च्यां प्रतिष्ठापितस्य काञ्ची कामकोटिपीठस्य या गुरुपरम्परा अनुवर्तते तस्यां गुरुपरम्परायाम् अस्मत् परमगुरवः तथा गुरवश्च ये श्री श्री चन्द्रशेखरेन्द्र सरस्वती शङ्कराचार्याः तथा अस्माकं गुरवः ये श्री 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 जयेन्द्र सरस्वती शङ्कराचार्याः एते सर्वेपि लोकोद्धारणार्थं लोकस्य उपकारार्थं धर्मस्य संरक्षणार्थं श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादशङ्करं लोकशङ्करमिति अभिप्रायस्य कार्यरूपेण निर्वहणार्थम् अनेक शुकस्य गीतं श्रूयते। अनेक धार्मिक सामाजिक कार्याणि कृत्वा अस्माकम् इदानीमपि अन्य रूपेण अनुग्रहं वितरन्तो वर्तन्ते। तेषाम् अनुग्रहबलेन यः अद्य कार्यक्रमः सम्पन्नः तस्य वैदिकाङ्गत्वेन योगपट्टसहित नामस्य उद्घोषणमपि अङ्गभूतमिति मत्वा इदानीं या परम्परा अनुवर्तते शङ्करभगवत्पादतः आरभ्य सुरेश्वराचार्याः सर्वज्ञात्म सरस्वती स्वामिपादाः इति तत्प्रभृति या परम्परा अस्माकं चन्द्रशेखरे सरस्वती स्वामिपादाः जयेन्द्र सरस्वती स्वामिपादाः इति या परम्परा अनुवर्तते तस्यां परम्परायाम् अद्य अस्माकं सौभाग्यवशेन तेषाम् अनुग्रहबलेन तेषामेव अनुग्रहबलेनैव एतत् कार्यं सुसम्पन्नमिति धिया नामरूपे व्याकरवाणी इति विद्यते तत्र एतेषां नामकरणम् इति धिया सत्य चन्द्रशेखरेन्द्र सरस्वती सत्य चन्द्रशेखरेन्द्र सरस्वती सत्य चन्द्रशेखरेन्द्र सरस्वती इति नाम्ना एतान् सर्वेपि भक्ताः स्तुवन्तः नमन्तः
ಧ್ಯಾಯನ್ ಸ್ತುವನ್ ನಮಸ್ಯಂಶ್ಚ ಯಜಮಾನಸ್ತಮೇವ ಚ ಅನಾದಿನಿಧನಂ ಬ್ರಹ್ಮಸ್ವರೂಪಾಃ इति कृत्वा तद्विषये एतादृशनाम्ना सहित गुरुपरम्परां सर्वेपि भक्ताः ध्यात्वा गुरु अनुग्रहेण गुरोरनुग्रहादेव पुमान् पूर्णः प्रजायते प्रशान्तये अद्वैतवासना आविर्भवति नान्यथा इति उक्तं प्रणमत हृदितान् नित्यमाचार्यपादान् इति आचार्यपरम्परां सर्वेपि स्तुवन्तु तदनुग्रहेण सर्वेषां श्रेयः परम्पराः परम्परा अनुग्रहेण श्रेयः परम्पराः सर्वेपि अवाप्नुवन्ति इति चन्द्रमौळीश्वरं मत्वा सर्वेषां कृते आशीः प्रदीयते नारायण हर हर शंकर हर हर शंकर।